अहं नवमकक्षायां पठामि। गणतन्त्रदिनस्य शुभाशयाः। अद्य अस्माकं राष्ट्रस्य गणराज्यदिनस्य सम्मेलनम् अवसरम् अस्ति। अस्मिन् पुण्यदिने भारतस्य संविधानं प्रवर्तितं च भवति। 50-उत्तर-19-तमे वर्षे जनवरी मासस्य 17-तमे दिने भारतस्य संविधानं स्वीकृतं च। अयं दिवसः केवलम् उत्सवस्य दिवसः निमित्तं न, अपि तु अस्माकम् उत्तरदायित्वानां स्मरणार्थं च। अस्माकं संविधानम् अस्मान् समानता, स्वतन्त्रता, बन्धुत्वं च पाठयति। वर्तमानकाले युवकः राष्ट्रस्य शक्तिः। वयं सर्वे मिलित्वा भारतम् एकं शक्तिशालीं समृद्धं च राष्ट्रं करणीयम्। विज्ञानं, प्रौद्योगिकी, शिक्षणं च अस्माकं प्रमुखलक्ष्यम् अस्ति। अस्माभिः स्वधर्मपालनं, राष्ट्राय निष्ठा च अर्पणीयम्। गीतेः श्लोकः स्मर्तव्यम्। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि। धन्यवादः। पुनर्मिलामः।